तिलकं ललाटे पटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुकरे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपाश्रीमये जयते गोपालचूडामणि गोपालचूडामणि शान्ताकारं भुजगशयनं पद्मनाभं श्रीशं स्वाधान्तं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगवृद्धानगम्यं वन्दे विष्णुभयघोरं सर्वलोकैकनाथं सर्वलोकैकनाथम्। ॐ अक्षस्त्रगपरशुं गदेशकुलिशं पद्मं धनुषकुण्डलां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशु सुदर्शने च दधतीं हस्तै प्रसन्नाननां सेवे शैरिविमर्दनी महालक्ष्मीजस्थितां लक्ष्मीं सरोजस्थिताम्। ॐ व्यासाः पद्मासनस्था विपुलकडितडे पद्मपत्रायताक्षी गम्भीरावर्तनाभयस्तनभरणमृता शुभ्रवस्त्रोदरीया या लक्ष्मी दिव्यैरूपैः मणिगणखचितैः स्नापिता हेमकुम्भैः सा नित्यं पद्म वसतु मम गृहे सर्वमाङ्गल्ययुक्ता सर्वमाङ्गल्ययुक्ता। ॐ भूर्भुवस्सुः श्रीलक्ष्मीनराभ्यां ध्यानाख्यावनाख्यासनात् अक्षत समर्पयामि। ठाकुर जी को भी फूल चढ़ा दीजिए।